नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मातृता मुखमृषा द्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रतिकर्म व्यवस्थोपपत्तिः इति प्रकरणस्य पाठः आरब्धः अस्ति। आदौ तावत् स्वकीयमतरीत्या प्रतिकर्म व्यवस्था उपपद्यते इति सिद्धिकारैः प्रतिपादितम्। ततः परमेव न्यायामृतकाराणाम् अस्यां प्रक्रियायां ये आक्षेपाः तेषाम् आक्षेपाणां क्रमेण समाधानं कर्तुम् अग्रिमः ग्रन्थः प्रवृत्तः वर्तते। गतकक्षायां केषाञ्चित् आक्षेपाणां समाधानम् अस्माभिः पठितम्। संक्षेपेण तं ग्रन्थसन्दर्भं स्मृत्वा अग्रे अनुवर्तनं क्रियते। प्रथमः प्रश्नः प्रतिकर्मव्यवस्था प्रक्रियायां प्रथमः प्रश्नः न्यायामृतकारैः कृतः। यदि घटपटादीनां कल्पितत्वं स्वीक्रियते तर्हि तेषां प्रतिभासमात्रशरीरत्वं भवेत्। तर्हि यथा शुक्तिरूप्ये इन्द्रियसन्निकर्षाधीना व्यवस्था नास्ति तद्वत् घटपटादिप्रपञ्चेऽपि इन्द्रियसन्निकर्षाधीना प्रतिकर्म व्यवस्था न उपपादयितुं शक्येत इति प्रथमः प्रश्नः। समाधानं तु किम् इत्युक्ते कल्पितत्वं प्रतिभासमात्रशरीरत्वे तन्त्रं न। कल्पितत्वमस्ति चेत् प्रतिभासमात्रशरीरत्वं भवेत् इति नियमो नास्ति। इदं तु अस्माभिः अन्यस्मिन् प्रकरणे अपि दृष्टम्। इहापि प्रकारान्तरेण इदमेव उपपादितं वर्तते। तथा च कल्पितं द्विविधं प्रातिभासिकं व्यावहारिकं च। भवदुक्तप्रकारेण प्रातिभासिकस्थले इन्द्रियसन्निकर्षाधीना व्यवस्था मा भूत् नाम व्यावहारिकस्थले तु इन्द्रियसन्निकर्षाधीना व्यवस्था भविष्यति इति संक्षेपेण। तत्र विस्तृतः विचारः अस्ति, मध्ये मध्ये अवान्तरप्रश्नाः सन्ति। प्रकृते तु एतावदेव स्मर्तव्यं। कल्पितस्य द्वैविध्यं स्वीकृतमस्ति। व्यावहारिकं यत् कल्पितं तत्र तु इन्द्रियसन्निकर्षाधीना व्यवस्था उपपद्यते। तदर्थं विश्वस्य सत्यत्वम् अङ्गीकर्तव्यम् इति आग्रहो नास्ति। ततः परम् अन्यः प्रश्नः कृतः आसीत्। परोक्षस्थले वृत्तेरेव प्रकाशकत्वं यथा स्वीक्रियते तद्वत् अपरोक्षस्थले अपि वृत्तेरेव प्रकाशकत्वं भवतु। किमर्थं वृत्त्युपरक्तचैतन्यं प्रकाशकम् इति उच्यते इति अपरः आक्षेपः कृतः।
तस्य एकेन वाक्येन समाधानं वक्तव्यं चेत् परोक्षस्थले अपि वृत्तेः प्रकाशकत्वम् अस्माभिः नाङ्गीक्रियते, किन्तु वृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वम् अङ्गीक्रियते। तर्हि न्यायामृतकारैः उक्तः दृष्टान्तः एव असिद्धः इति द्वितीयस्य प्रश्नस्य समाधानम्। किंच वृत्तेः प्रकाशकत्वम् अस्तु इति यदा उच्यते तदानीं साक्षात् समाधानं भवति। वृत्तिस्तु अंतःकरणपरिणामः, अंतःकरणस्य जडत्वात् वृत्तेरपि जडत्वमेव अङ्गीकृतम्, अतः वृत्तेर्जडत्वादपि प्रकाशकत्वं नोपपद्यते इति एतावत्पर्यन्तं गतकक्षायाम् अस्माभिः पठितम्। पद्य प्रकारान्तरेण आक्षेपो वर्तते। तत्र कीदृशः प्रश्नः इत्युक्ते असदुत्तरं जातिः इति, जातिः इति प्राचीनतार्किकैः कश्चित् पदार्थः उक्तः, तादृशः एकः प्रश्नः अस्ति। इत्युक्ते एतादृशः प्रश्नः तत्र जल्पकथायां नैव उद्भावनीयः, तादृशः प्रश्नः कश्चिदस्ति। इतः परं पश्यन्तु। न च वृत्तौ अंतःकरण अवृत्त्यापि स्वप्रकाशत्वं ज्ञानवत् इति वाच्यम् इति अस्ति पंक्तिः। सम्यक् अद्य ये प्रश्नाः अस्माभिः चिन्त्यन्ते तत्र पूर्वोक्तरीत्या परस्परं संगतिर्न भवति, केनचित् क्रमेण प्रश्नाः कृताः। तद्वदयमपि एकः प्रश्नः अस्ति। अंतःकरणे ज्ञानत्वं वर्तते वा? अंतःकरणे ज्ञानत्वं न वर्तते, किन्तु अंतःकरण वृत्तौ ज्ञानत्वं वर्तते। अंतःकरणे ज्ञानत्वं नास्ति चेदपि अंतःकरण वृत्तौ ज्ञानत्वं वर्तते। तद्वदेव अंतःकरणे स्वप्रकाशत्वं नास्ति चेदपि वृत्तौ स्वप्रकाशत्वं भवतु। भवता किमुक्तम्? अंतःकरणवृत्तेः जडत्वात् तस्याः प्रकाशत्वं नोपपद्यते इति उक्तं किल। तत्र न्यायामृतकारैः प्रश्नः क्रियते, अंतःकरणे ज्ञानत्वं नास्ति चेदपि अंतःकरणवृत्तौ ज्ञानत्वम् अस्ति इति त्वया यथा उच्यते, तद्वत् अंतःकरणे स्वप्रकाशत्वं नास्ति चेदपि वृत्तौ स्वप्रकाशत्वं भवतु इति प्रश्नकर्तुः आशयः। वृत्तौ अंतःकरण अवृत्त्यापि स्वप्रकाशत्वं ज्ञानत्ववत् वृत्तौ ज्ञानत्वं वर्तते, अंतःकरण अवृत्ति ज्ञानत्वं वृत्तौ वर्तते। सरलया भाषया अंतःकरणे ज्ञानत्वं न वर्तते, किन्तु वृत्तौ वर्तते। तद्वत् स्वप्रकाशत्वमपि अंतःकरण वृत्ति मास्तु, किन्तु सॉरी स्वप्रकाशत्वम् अंतःकरणे मास्तु, अंतःकरण वृत्तौ भवितुमर्हति ज्ञानत्ववत्। पश्यन्तु, सरलः विचारः, पंक्तिः किञ्चिदिव क्लिष्टा भाति, किन्तु तथा महान् क्लेशो नास्ति। अंतःकरणे ज्ञानत्वं नास्ति चेदपि वृत्तौ ज्ञानत्वं स्वीक्रियते खलु। तद्वत् अंतःकरणे स्वप्रकाशत्वं नास्ति चेदपि अंतःकरण वृत्तौ स्वप्रकाशत्वं स्वीक्रियताम्। वृत्तेर्जडत्वमिति किमर्थमुच्यते इति प्रश्नकर्तुः आशयो वर्तते। न च वृत्तौ अंतःकरण अवृत्ति अपि स्वप्रकाशत्वं ज्ञानत्ववत् इति न च वाच्यम्। समाधानं सरलम्। भोः, वृत्तौ स्वप्रकाशत्वं स्वीक्रियते चेत् अनन्ताः वृत्तयः सन्ति, तासु सर्वासु प्रकाशरूपत्वं स्वीकर्तव्यम् आपतति। तदपेक्षया चैतन्यस्य एकस्य प्रकाशरूपत्वं भवतु, वृत्त्यतिरिक्तं चैतन्यम् एकं स्वप्रकाशं भवतु, एकेन चैतन्येन एव सर्वत्रापि प्रकाशव्यवहारः कारयितुं शक्यते। पश्यन्तु, वृत्तेः स्वस्याः प्रकाशरूपत्वं नास्ति चेदपि चैतन्य सम्बन्धात् तत्र प्रकाशत्वव्यवहारः भवितुम् अर्हति किल। यदा मया उच्यते वृत्त्या घटः प्रकाश्यते, तस्य कोऽर्थः? वृत्त्युपरक्तचैतन्यं घटस्य प्रकाशकमित्यर्थः।
तर्हि चैतन्यस्य प्रकाशरूपत्वं तावत् श्रुतिसिद्धं वर्तते। तर्हि एकस्यैव स्वप्रकाशत्वं स्वीकृत्य अन्यत्र अपि तत्सम्पर्कात् प्रकाशरूपत्वम् अस्ति इति वक्तुं शक्यते चेत् पृथक् पृथक् सर्वासु वृत्तिषु प्रकाशरूपत्वं किमर्थम् अङ्गीकर्तव्यं, गौरवं किल भविष्यति। एकेनैव तत्र प्रथममिथ्यात्वेपि इदम् आगतमस्ति। स्मरन्ति चेत् पश्यन्तु, वृत्तयस्तावदनन्ताः सन्ति तासां सर्वासां स्वप्रकाशत्वं कल्प्यते चेत् महद्गौरवं भविष्यति इति एकः विचारः। तदेव अत्र उक्तं, स्वप्रकाश आत्मसम्बन्धेनैव तस्याः प्रकाशत्वोपपत्तौ तत् स्वप्रकाशत्वे मानाभावात्। स्वप्रकाशम् एकं चैतन्यं वर्तते, तत्सम्बन्धादेव वृत्तेः प्रकाशत्वं व्यवहर्तुं शक्यते। तर्हि एकस्य स्वप्रकाशत्वं स्वीकृत्य सर्वापि व्यवस्था उपपादयितुं शक्यते चेत् अनन्तानां वृत्तीनां स्वप्रकाशत्वं कुतः कल्पनीयं, मानं विना। मानमस्ति चेत् स्वीकर्तुं शक्यते, वृत्तेः स्वप्रकाशत्वे मानम् अस्ति चेत् स्वीक्रियताम्, किन्तु मानं नास्ति, चैतन्य संपर्कादेव वृत्तेः प्रकाशत्वम् उपपद्यते चेत् अनन्तानां वृत्तीनां स्वप्रकाशत्वकल्पने गौरवं, मानं च नास्ति इति आचार्यैः उच्यते। इयमेका युक्तिः। अपरा युक्तिः का इत्युक्ते, वृत्तिः चैतन्यरूपं ज्ञानम् इत्यनयोः भेदेन व्यवहारोऽपि लोके वर्तते। कथमिति पश्यन्तु। अहं घटं जानामि इत्यपि व्यवहारः वर्तते, घटः प्रकाशते इत्यपि व्यवहारः वर्तते। जानामि इत्यत्र यो धातुः सः सकर्मकः, प्रकाशते इति तु अकर्मकः। तर्हि प्रकाशते इत्यत्र धात्वर्थः चैतन्यरूपा संवित्, जानामि इत्यत्र धात्वर्थः वृत्त्युपरक्तं चैतन्यम्। इत्युक्ते वृत्तेः संविदश्च परस्परं भेदो वर्तते, स च भेदः अनुभवसिद्धः। अतएव घटं जानामि इत्यपि व्यवहारः अस्ति, घटः प्रकाशते इत्यपि व्यवहारः अस्ति। कथनस्य तात्पर्यं किम् इत्युक्ते, संवित् वृत्त्यतिरिक्तत्वेन अनुभूयते। संवित् प्रकाशः, चैतन्यरूपप्रकाशः वृत्त्यपेक्षया अतिरिक्तः अनुभूयते इति वर्तते। अनुभवद्वयं तदर्थं परिशीलनीयं। घटम् अहं जानामि इत्यत्र ज्ञाधात्वर्थः वृत्तिरूपं ज्ञानं, घटः प्रकाशते इत्यत्र धात्वर्थः संवित् प्रकाशः, स्वप्रकाशं चैतन्यं तत्र विवक्षितं वर्तते। तदेव अग्रे वदन्ति, किञ्च घटं जानामि इति अनुभूयमान सकर्मकवृत्त्यन्या संवित् घटप्रकाशरूपा घटः प्रकाशते इत्याकारक अनुभव सिद्धा एव। वृत्त्यतिरिक्ता संवित् अनुभव सिद्धा एव। वृत्तिः कुत्र अनुभूयते, घटं जानामि इत्यत्र सकर्मकतया यत् ज्ञानम् अनुभूयते तत् वृत्तिरूपं ज्ञानम्, किन्तु तदपेक्षया अतिरिक्ता संवित् घटः प्रकाशते इत्यत्र धात्वर्थो भवति। तदेव अत्र उक्तं, वृत्त्यतिरिक्तं प्रकाशरूपं चैतन्यम् अनुभवसिद्धम् इत्येतत् प्रदर्श्यते। घटम् अहं जानामि इत्यत्र धात्वर्थः वृत्तिः सकर्मकतया अनुभूयते, घटः प्रकाशते इत्यत्र तु चैतन्यम् अकर्मकतया भाति। तर्हि अनुभवेपि वैलक्षण्यमस्ति इति। किञ्च घटं जानामि इति अनुभूयमान सकर्मकवृत्त्यन्या संवित् घटप्रकाशरूपा
घटः प्रकाशते इत्याकारक अनुभव सिद्धैव इति सिद्धान्तिना उक्तम्। एतदुपरि न्यायामृतकाराणां कश्चित् प्रश्नः। भोः शब्दस्वभावः तादृशः। जानामि इत्यत्र धातुः सकर्मकः, प्रकाशते इत्यत्र धातुः अकर्मकः। यद्यपि धात्वर्थः समानः किन्तु शब्दस्वरूपं तथा। तैः उदाहरणमपि उच्यते। करोति इत्यत्र यो धात्वर्थः, यतते इत्यत्रापि स एव धात्वर्थः, किन्तु करोति हि सकर्मकः, यतते इति तु अकर्मकः। केवलं कश्चित् धातुः सकर्मकः कश्चित् अकर्मकः इत्येतावता तयोः धातोः अर्थो विलक्षणः इति कथम्? सः शब्दस्य स्वभावः। जानामि इति सकर्मकः, प्रकाशते इति अकर्मकः। शब्दस्वभावः तादृशः, तावता पदार्थभेदः भवति वा? जानामि इत्यत्र धातोः सकर्मकत्वम् अस्ति इति कृत्वा तत्र धात्वर्थः वृत्तिरूपं ज्ञानम्। प्रकाशते इत्यत्र धातुः अकर्मकः, तर्हि धात्वर्थः संवित् प्रकाशः इति कथं वक्तुं शक्यते? शब्दस्य स्वभावः इति भवतु। यथा करोति यतते, करोति हि सकर्मकः, यतते इति तु अकर्मकः। धात्वर्थस्तमानः। करोति इत्यत्र कः अर्थः? प्रयत्नः इत्येव अर्थः। यतते इत्यत्रापि कृतिरेव। करोति हि इत्यस्यापि कृतिरेव अर्थः, यतते इत्यत्रापि धात्वर्थः कृतिरेव। किन्तु यतते इति अकर्मकः, करोति इति सकर्मकः। तद्वद्भवतु। जानाति, प्रकाशते, शब्दस्वभावः तादृशः इति। अन्यदेकम् उदाहरणं वक्तुं शक्यते। गच्छति इति सकर्मकः, चलति इति तु अकर्मकः। पश्यतु, रामः ग्रामं गच्छति। गमलृ गतौ इत्येव धातुः वर्तते। रामः चलति इत्यत्रापि गत्यर्थकः एव चल धातुः वर्तते, किन्तु रामः ग्रामं चलति इति नास्ति प्रयोगः, यतोहि चलति हि अकर्मकः, गच्छति हि सकर्मकः। तर्हि धात्वर्थः समानः किन्तु शब्दस्य स्वभावस्तादृशः इति स्वीकर्तव्यं किल इति न्यायामृतकारैः प्रश्नः क्रियते। तत्र सिद्धान्तिना उच्यते अयमपि दृष्टान्तः असिद्धः। सामान्यतया करोतेः यः अर्थः स एव यतत्यर्थः। उभयत्र धात्वर्थः समानः इति भवान् वदति, वस्तुतः धात्वर्थः समानो न। गच्छति इत्यत्र धात्वर्थः अन्यः, चलति इत्यत्र धात्वर्थः अन्यः। अन्यः इत्युक्ते ईषद् वैलक्षण्यं वर्तते। केवलं शब्दस्वभावस्तादृशः, कदाचित् सकर्मको भवति कदाचित् अकर्मको भवति इति न, किन्तु वैलक्षण्यं वर्तते। यतते इत्युक्ते धात्वर्थः प्रयत्नमात्रं, किन्तु करोति इत्युक्ते अनुकूलयत्नः। यत्किञ्चित् कार्यानुकूलः यत्नः करोति इत्यत्र धात्वर्थः, यत्नसामान्यं यतते इत्यत्र धात्वर्थः। एवमेव गच्छति इत्यत्रापि उत्तरदेशसंयोगफलकः व्यापारः गच्छति इत्यत्र धात्वर्थः, कंपनमात्रं चल धात्वर्थः। धात्वर्थः समानः न, किञ्च इदं पश्यन्तु, प्रश्नः कः? करोति यतते इत्यत्र एकस्यैव धात्वर्थस्य कदाचित् सकर्मकत्वेन अनुभवः कदाचित् अकर्मकत्वेन अनुभवः तद्वत् प्रकृतेऽपि अस्तु। इत्युक्ते प्रकाशते जानाति इत्यत्र धात्वर्थः समानो भवतु, एकत्र धात्वर्थः वृत्तिरूपं ज्ञानम् अपरत्र संविद्रूपं ज्ञानम् इति किमर्थं स्वीक्रियते? तत्र समाधानं भवतां दृष्टान्तः सम्यक् नास्ति। वैयाकरणाः अपि तथैव वदन्ति। तत्र काचित् कारिका वर्तते, क्रियो अकर्मकतापत्तेः न हि यत्नोऽर्थ इष्यते किन्तु उत्पादनमेव। यदि केवलं यत्नः इति करोति इति धात्वर्थः स्यात् तर्हि तस्य धातोः अकर्मकतापत्तिः। अतः यत्नमात्रं करोति इत्यत्र धात्वर्थो न, किन्तु उत्पत्त्यनुकूलो यत्नः करोति इत्यस्य अर्थः। यतते इति तु यत्नसामान्यम् अर्थः। एवमेव चलति इति कंपनमात्रम् अर्थः। गच्छति इत्युक्ते उत्तरदेशसंयोगानुकूलः व्यापारः इत्यर्थः। केवलं शब्दस्वभावः तथा इति न वक्तव्यं, धात्वर्थोऽपि भिद्यते। तर्हि प्रकृतेऽपि जानाति
प्रकाशते इत्यत्र धात्वर्थो भिद्यते। जानाति इत्यत्र वृत्तिरूपं ज्ञानं धात्वर्थः, प्रकाशते इत्यत्र संविद्रूपं ज्ञानं धात्वर्थः। पश्यन्तु, मया विचारः उक्तः, इदानीं पङ्क्तिसमन्वयः कर्तव्यः। किञ्च घटं जानामि इति अनुभूयमान सकर्मक वृत्त्यन्या संवित् घट प्रकाश रूपा घटः प्रकाशते इत्याकारक अनुभव सिद्धा एव। इदं सिद्धान्तिना उक्तम्। एतदुपरि प्रश्नः न च करोति यतते चलति गच्छति इत्यादौ एकार्थत्वे अपि सकर्मक अकर्मक स्वभावत्व दर्शनात् अत्रापि एकार्थत्वेपि तथा स्यादिति वाच्यम्। करोति यतते अनयोः एकार्थत्वं वर्तते, समानार्थकत्वं वर्तते, तथापि करोतेः सकर्मकत्वं, यतति इत्यत्र अकर्मकत्वं, तद्वत् प्रकृतेऽपि अस्तु इति प्रश्नः। उत्तरम् इति न च वाच्यं, तत्रापि एकार्थत्व अभावात्। करोति इत्यस्य अन्यः अर्थः, यतते इत्यस्य अन्यः अर्थः। यतते इत्यत्र यत्नसामान्यम् अर्थः, करोतेः तु इत्युक्ते धात्वर्थस्य तु अनुकूलयत्नः इति। एवमेव इदमेव उत्तरं। पङ्क्तिं पठामि, पश्यन्तु। तत्रापि एकार्थत्व अभावात् अनुकूलयत्नो हि कृञ् धात्वर्थः, यत्यर्थस्तु यत्नमात्रम्। एवं गम्यर्थः उत्तरसंयोगफलकः स्पन्दः, चलत्यर्थस्तु स्पन्दमात्रम्। तथा च एकार्थत्वे एकार्थकत्वे कुत्रापि न सकर्मकत्व अकर्मकत्व व्यवस्था। इत्युक्ते धात्वर्थः समानः, किन्तु शब्दस्वभावः तादृशः यत् एकः धातुः सकर्मकः एकः अकर्मकः इति कुत्रापि न दृश्यते। यदि सकर्मकत्वम् अकर्मकत्वम् अस्ति तर्हि किञ्चित् तत्र कारणमस्ति, धात्वर्थो भिद्यते। तर्हि प्रकृतेऽपि जानाति इति सकर्मकः, प्रकाशते इति अकर्मकः, तर्हि तत्रापि धात्वर्थो भिन्नः इति वक्तव्यम्। को भेदः? जानाति इत्युक्ते वृत्तिरूपं ज्ञानं धात्वर्थः, प्रकाशते इत्युक्ते संविद्रूपं ज्ञानं। तथा च किं जातम्? एतादृशः पृथक् वृत्त्यपेक्षया पृथक् संविद्रूप प्रकाशः अनुभवः सिद्धः इति जातम्। अयमेकः प्रश्नः। इतः परं प्रकारान्तरेण प्रश्नो वर्तते। पश्यन्तु, किं जातम्? प्रकाशते इति अकर्मकः, तद्वत् अन्यः प्रयोगः मया क्रियते। परिणमते, परिणमते इति अकर्मकः खलु धातुः, परिणमते इति अकर्मको धातुः। तर्हि वृत्तिरूपं ज्ञानमिति व्यवह्रियते खलु। का सा वृत्तिः? अंतःकरणस्य परिणामः। अंतःकरणस्य परिणामः किल वृत्तिरित्युच्यते। पश्यन्तु, प्रश्नः कथं? परिणते इति अकर्मकः, अंतःकरणस्य परिणामरूपा वृत्तिः तु जानाति न अभिधीयते, स तु सकर्मकः इति कथं भवेत् इति प्रश्नकर्तुः आशयः। परिणामः खलु वृत्तिरूपं ज्ञानम् इत्युक्ते अंतःकरणस्य परिणामः। परिणमते इति तु अकर्मकः, तर्हि जानाति इति सकर्मकः कथं भवेत् इति। जानाति इत्यत्र यदि वृत्तिरूपं ज्ञानं धात्वर्थः, वृत्तिरूपं ज्ञानम् इत्युक्ते अंतःकरणस्य परिणामः खलु। परिणमते इति तु अकर्मकः, जानाति इति तु सकर्मकः, तत् कथम् इति प्रश्नः वर्तते। परिणमते इति अकर्मकः, वृत्तिरूपं ज्ञानं तु अंतःकरणस्य परिणामः, तर्हि कथं सकर्मकत्वं जानाति इत्यस्य इति प्रश्नः। कुत्र गतं? न च त्वन्मते परिणतेः अकर्मकत्वात् परिणति विशेषभूतायाः वृत्तेः कथं सकर्मकत्वम्? प्रश्नः अवगतः? उत्तरमुच्यते। किम् उत्तरम्? उत्तरं सरलं वर्तते। आदौ उदाहरणं वदामि। देवदत्तः तिष्ठति, देवदत्तः ग्रामं गच्छति न वा इति प्रश्नः। देवदत्तः ग्रामं न गच्छति, देवदत्तः तिष्ठति। तिष्ठति इत्यत्र धात्वर्थः कः? स्थितिः।
देवदत्तः ग्रामं न गच्छति इत्यपि उच्यते। अगमनं, तिष्ठति इत्यत्रापि अगमनम् एव विवक्षितं, न गच्छति इत्यत्रापि अगमनम् एव विवक्षितं वर्तते। किन्तु न गच्छति इति यदा उच्यते तदानीं सकर्मकः, ग्रामं न गच्छति इति। तिष्ठति इति यदा उच्यते तदानीम् अकर्मकः। यद्यपि तर्हि एकस्यैव रूपान्तरेण सकर्मकत्वम् अस्ति, रूपान्तरेण अकर्मकत्वम् अस्ति इति लोके दृष्टम्। अन्यदेकम् उदाहरणम् उच्यते। देवदत्तः नगरात् ग्रामं गच्छति इत्युक्ते वस्तुतः एका एव क्रिया, किन्तु विवक्षाभेदेन मया प्रयोगः कथं कर्तुं शक्यते, नगरं परित्यज्य ग्रामं गच्छति इति। वस्तुतः क्रिया द्वयमस्ति वा, परित्यज्य गच्छति इति यद्यपि मया व्यवह्रियते, तथापि क्रिया तु एका एव, किन्तु विवक्षा तादृशी इति कृत्वा नगरात् इति तत्र अपादानकारकम् आगतम्। एवमस्ति लोके व्यवहारः। रूपान्तरेण सकर्मकत्वं, रूपान्तरेण अकर्मकत्वम् इति अस्ति। तर्हि इदानीं तस्य प्रश्नः कः इत्युक्ते, परिणतेः अकर्मकत्वं, वृत्तिस्तु अन्तःकरणस्य परिणामः, तस्याः कथं सकर्मकत्वम् इति प्रश्नः खलु। तर्हि एकेन रूपेण परिणामत्वं विवक्षितं चेत् अकर्मकत्वं, ज्ञानत्वं विवक्षितं चेत् सकर्मकत्वम् इति तत्र उत्तरम्। पश्यन्तु, न च त्वन्मते परिणतेः अकर्मकत्वात् परिणति विशेषभूतायाः वृत्तेः कथं सकर्मकत्वम् इति वाच्यम् इति न च वाच्यं। कुतः? एकस्य हि सकर्मकत्व अकर्मकत्वे एकरूपेण विरुद्धे, न तु रूपान्तरेणापि मानाभावात्। यथा स्थितेः इत्युक्ते तिष्ठति इत्यत्र धात्वर्थः स्थितिः, यथा स्थितेः अकर्मिकायाः अपि अगमनत्वेन रूपेण सकर्मकत्वम्। न गच्छति इति उच्यते चेत् सकर्मकः धातुः, तिष्ठति इति उच्यते चेत् अकर्मकः। स्थितेः स्थितित्वेन रूपेण अकर्मकत्वम्, अगमनत्वेन रूपेण सकर्मकत्वम्। तद्वत् प्रकृतेऽपि तथा परिणतित्वेन रूपेण अकर्मिकायाः अपि वृत्तेः ज्ञानत्वेन रूपेण सकर्मकत्वं भविष्यति इति अदोषः। तिष्ठति इत्यस्य न गच्छति इत्यस्य च समानोऽर्थः, तथापि अगमनं सकर्मकं, स्थितिः अकर्मिका। तर्हि स्थितेः स्थितित्वेन रूपेण अकर्मकत्वम्, अगमनत्वेन रूपेण सकर्मकत्वम्। तद्वत् वृत्तेः परिणामत्वेन परिणामः खलु, तर्हि परिणामत्वेन रूपेण अकर्मकत्वम्, ज्ञानत्वेन रूपेण सकर्मकत्वं भविष्यति। अतः अयं दोषो नास्ति जातम्। यथा स्थितेः अकर्मिकायाः अपि अगमनत्वेन रूपेण सकर्मकत्वं, तथा परिणतित्वेन रूपेण अकर्मिकायाः अपि वृत्तेः ज्ञानत्वेन सकर्मकत्वं भविष्यति इति अदोषः इति जातम्। तर्हि एतावता वृत्तेः प्रकाशकत्वं नास्ति, किन्तु वृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वं, वृत्तेस्तु जडत्वमेव इति जातम्। किञ्च परोक्षस्थले अपरोक्षस्थले च किं वैलक्षण्यम् इत्यपि उक्तं। विषयावच्छेदेन विषयावच्छेदेन आवरणभङ्गो नास्ति परोक्षस्थले, अपरोक्षस्थले तु विषयावच्छेदेन आवरणभङ्गो वर्तते। तर्हि भग्नावरणकचित् उपरागः यत्र वर्तते तत् अपरोक्षम् इति उच्यते, प्रमात्रभेदः अपेक्षितः इत्येतत् सर्वम् एतावता प्रतिपादितम्। तदुपरि एकः प्रश्नः, ननु तर्हि अतीतः प्रकाशते इति धीर्न स्यात्। अतीतः प्रकाशते, अतीतः इत्युक्ते घटः, अतीतः घटः प्रकाशते इति धीर्न स्यात्। कुतः? प्रकाशते इत्यस्य कोऽर्थः चैतन्यतादात्म्येन भासते। प्रकाशते इत्यत्र संविद्रूपः प्रकाशः इति खलु उक्तं। प्रकाशते इत्युक्ते संविद्रूपः प्रकाशः धात्वर्थः। तर्हि प्रकाशते इत्युक्ते चैतन्यतादात्म्येन भासते इत्यर्थः। तर्हि अतीतः प्रकाशते इति वक्तुं शक्यते वा? अतीतस्तु नास्ति खलु इदानीम्। अतीतस्य चैतन्यतादात्म्येन प्रकाशो भवति इति कथं? तर्हि अतीतः प्रकाशते इति व्यवहारो न स्यात् इति प्रश्नकर्तुः आशयः। समाधानं किम्? इष्टावक्तिः। सम्यक्, अतीतः प्रकाशते इति वस्तुतः नैव वक्तव्यम्। अतीतस्य अतीतत्वादेव तादात्म्येन भानं नास्ति अधुना इति प्रथमं समाधानं।
ननु तर्हि अतीतः प्रकाशते इति धीर्न स्यात् न इष्टापत्तेः। इष्टापत्तिरेव वस्तुतः तथा प्रयोगः न कर्तव्यः, किन्तु तथापि द्वितीयमेकं समाधानम् उच्यते। किमर्थं द्वितीयं समाधानम् इत्युक्ते पश्यन्तु, पर्वतो वह्निमान् इत्याकारिका अनुमितिर्जाता। अनुमितौ किं किं भासते इति यदि प्रश्नः क्रियते तर्हि उत्तरम् उच्यते अनुमितौ वह्निर्भासते, अनुमितौ वह्निः प्रकाशते। किन्तु वह्निः अतीतोऽपि प्रकाशते इति कदाचित् व्यवह्रियते। इदानीं पर्वतः अतीतवह्निमान् अतीतधूमात् इत्युक्ते सम्यगेव, तर्हि तत्र अतीतः वह्निः प्रकाशते न वा, ज्ञानस्य विषयो भवति न वा इत्युक्ते तथा व्यवहारः क्रियते। तर्हि तादृशस्थले प्रकाशते इति कथं व्यवहर्तुं शक्यते इति यदि प्रश्नः, तर्हि तत्रापि समाधानं वक्तुं शक्यते। किं समाधानम् इत्युक्ते अतीतेन पदार्थेन सह, अतीतेन पदार्थेन सह वृत्तिप्रतिफलितचैतन्यसम्बन्धो वर्तते। वृत्तिः परोक्षवृत्तिरेव, वृत्तिप्रतिफलितचैतन्य उपरागः तत्र अतीतेन सह अपि वर्तते। कथं वर्तते इति एकः प्रश्नः। इत्युक्ते तत्र नैयायिकानां दृष्टान्तं वदामि अहम्। नैयायिकानां मते अपि पर्वतो वह्निमान् इति अनुमित्यात्मकं ज्ञानं तच्च परोक्षज्ञानमेव। तत्र नैयायिकान् पृच्छन्तु अस्मिन् ज्ञाने कः विषयः? पर्वतः विषयः, वह्निश्च विषयः। तर्हि वह्नौ ज्ञानविषयता वर्तते इति तार्किकाः वदन्ति। वह्नौ ज्ञानविषयता वर्तते। वह्निः नास्त्येव किल, तत्र कथं ज्ञानविषयता इति यदि प्रश्नः क्रियते तर्हि तैरपि इदमेव उत्तरमुच्यते, अतीतेऽपि वह्नौ ज्ञानविषयता भवितुमर्हति। अतीते वा अनागते वा वह्नौ ज्ञानविषयता भवितुमर्हति। विषयता इति तादृशो धर्मः यः अतीते विद्यमाने अनागतेऽपि भवितुमर्हति इति तैः तार्किकैरपि उच्यते। तद्वत् यदि परोक्षस्थलेऽपि प्रकाशते भासते इति व्यवहारः अस्ति तर्हि अतीतेन तेन सह वृत्त्युपरक्तचैतन्यसम्बन्धः वर्तते इति अस्माभिः कुतो न वक्तुं शक्यते। अतीतेन वह्निना सह अपि विषयावच्छेदेन आवरणभङ्गो नास्ति इति अन्यत्, किन्तु वृत्ति परोक्षवृत्तिः वर्तते। अत्रैव धी समुल्लासात् इति पूर्वमुक्तं। परोक्षस्थले वृत्तेर्बहिर्निर्गमनादिकं किमपि नास्ति, अन्तः एव धीः जायते, अन्तरेव धी समुल्लासात्। तद्वदेव वृत्तिः, वह्निविषयिणी वृत्तिः अन्तरेव जायतां नाम, किन्तु वृत्तिप्रतिफलितचैतन्यसम्बन्धः अतीतेनापि सह वर्तते। यथा नैयायिकैः अतीतेन अतीतस्य अनागतस्य ज्ञानविषयत्वम् अङ्गीक्रियते, तद्वत् अस्माभिरपि अतीतस्य अनागतस्य वृत्तिप्रतिफलितचैतन्यसम्बन्धित्वं स्वीक्रियते। चैतन्यसम्बन्धः अतीतेन सह अपि, चैतन्यसम्बन्धः इत्युक्ते वृत्तिप्रतिफलितचैतन्यसम्बन्धः अतीतेन सह अपि वर्तते इति स्वीकर्तुं शक्यते। तथा च क्लेशो नास्ति इति द्वितीयं समाधानं। वस्तुतः यदि सम्यक् व्यवहार नाम सम्यक् शास्त्रं ज्ञात्वा व्यवहारः कर्तव्यः तर्हि अतीतः प्रकाशते इति न वक्तव्यं। किन्तु यदि अतीतः भासते प्रकाशते इति व्यवहारः अस्ति तर्हि सः कथम् उपपादनीयः? वृत्तिप्रतिफलितचैतन्यसम्बन्धः अतीतेन सह अपि वर्तते इति उक्त्वा सः समर्थनीयः व्यवहारः इति उच्यते। पश्यन्तु, ननु तर्हि अतीतः प्रकाशते इति धीर्न स्यात् न इष्टापत्तेः इति मुख्यं समाधानं। द्वितीयं समाधानं, तत्रापि वृत्तिप्रतिबिम्बितचैतन्यसत्त्वेन प्रकाशते इत्यादि प्रयोगसम्भवाच्च। सम्यक् इदं जातम्। अग्रिमः प्रश्नः पुनः जातिरूपः प्रश्नः वर्तते। यत्किञ्चित् साम्यमादाय यत्किञ्चित् तत्र पृच्छते। आदौ एकं वदामि, पुस्तकं पश्यन्तु भवन्तः। तत्र पाठशोधनमस्ति मम पुस्तके। अहं पङ्क्तिं पठामि, तदनुसारेण पाठः शोधनीयः। ननु यथा अज्ञानविरोधिवृत्तौ अनुभवत्वं नास्ति इति भवेत्। केषुचित् पुस्तकेषु ज्ञानविरोधिवृत्तौ इति लिखितमस्ति, साक्षात् विपरीतम्। अज्ञान, भवतां पुस्तके कथमस्ति? अज्ञान इति खलु? एवम्, आमाम् अज्ञानं। तर्हि तथा स एव समीचीनः पाठः। अज्ञानविरोधिवृत्तौ इति पङ्क्तिः भवेत्। पश्यन्तु, कः प्रश्नः इत्युक्ते समीचीनः प्रश्नः न, जातिरेव। यत्किञ्चित् साम्यं स्वीकृत्य यत्किञ्चित् आपाद्यते,
किं जातम्? वृत्तिः अज्ञान विरोधिनी किंतु जड़ा। वृत्तिः अज्ञान विरोधिनी किंतु सा जड़ा। तस्यां वृत्तौ अनुभवत्वं नास्ति इति खलु। वृत्तिः जड़ा इत्यस्य कोऽर्थः? वृत्तौ अनुभवत्वं नास्ति। अनुभवत्वं कुत्र अस्ति? अनुभवत्वं चैतन्ये वर्तते। अनुभवत्वं चैतन्ये वर्तते। चैतन्यम् अज्ञान विरोधी वा? न। चैतन्यम् अज्ञान विरोधी न। साक्षी अज्ञानस्य साधकः न तु बाधकः। अधुनापि चैतन्यं वर्तते किन्तु अज्ञानमपि वर्तते खलु। चैतन्यं वर्तते चेदपि अज्ञानं वर्तते न वा? वर्तते। कुतः? चैतन्यम् अज्ञानस्य विरोधी न। इदम् अज्ञानं कदा नश्यति? अखण्डाकार वृत्तिः यदा जायते तदानीं खलु अज्ञानं नश्यति। तर्हि अखण्डाकार वृत्तिः अज्ञान विरोधिनी न तु चैतन्यं। चैतन्यं साक्षिरूपं तु अज्ञानस्य साधकं न तु बाधकम्। अज्ञानमस्ति इति साक्षिणा एव अवगन्तुं शक्यते। तर्हि मम इदानीं प्रश्नकर्तुः आशयः कः इत्युक्ते अनुभवत्वं चैतन्ये वर्तते तच्च चैतन्यम् अज्ञान विरोधी न। वृत्तिस्तु अज्ञान विरोधिनी किन्तु तत्र अनुभवत्वं नास्ति। तत्र जडत्वम् एव वर्तते। इदं वैलक्षण्यम् अवगतं किल? तर्हि पश्यन्तु इदमेकं साम्यं वर्तते। तत् साम्यम् उपयुज्य अहम् अन्यत्र किमपि अबद्धम् आपादयामि। किम् आपादयामि इत्युक्ते द्वेषविरोधिवृत्तौ इच्छात्वं न स्यात्। पश्यन्तु अज्ञानविरोधिवृत्तौ अनुभवत्वं नास्ति। अज्ञानविरोधिवृत्तौ अनुभवत्वं नास्ति। तद्वत् द्वेषविरोधिवृत्तौ इच्छात्वं न स्यादिति। द्वेषः इत्यपि एका वृत्तिः एव। अन्तःकरणस्य कामसङ्कल्पः विचिकित्सा श्रद्धा श्रद्धाधीः ह्रीः भीः एतत् सर्वं मन एव इति श्रुतिरस्ति खलु। तर्हि द्वेषो वा रागो वा इच्छा वा एताः सर्वाः अपि अन्तःकरणस्य वृत्तयः एव। तर्हि द्वेषः इत्यपि एका वृत्तिः। द्वेषविरोधिनी वृत्तिः इच्छारूपा इति स्वीक्रियते। द्वेषस्य अपोजिट् रागः इति खलु। यथा अज्ञानस्य अपोजिट् ज्ञानम् अथवा अनुभवः तद्वत् द्वेषस्य अपोजिट् इच्छा इत्युक्ते विरोधी वृत्तिः न तु अभावः। परस्परम् अभावरूपत्वं नास्ति। द्वेषो नास्ति इत्यस्य इच्छा अस्ति इति न अर्थः। इच्छा नास्ति इत्युक्ते द्वेषः अस्ति इत्यपि न अर्थः। किन्तु विरोधस्तु वर्तते। कस्मिंश्चित् पुरुषे मम द्वेषोऽपि वर्तते इच्छापि वर्तते इति न भवति। द्वेषः इच्छायाः विरोधी। अस्तु किं जातम्? अज्ञानविरोधिवृत्तौ अनुभवत्वं नास्ति तद्वत् द्वेषविरोधिवृत्तौ इच्छात्वमपि न स्यात्। तर्हि इच्छात्वं कुत्र स्यात् इत्युक्ते अन्यत्र कुत्रचित्। यथा अनुभवत्वम् अन्यत्र चैतन्ये स्वीकृतम्। अज्ञानविरोधिवृत्तिः तत्र अनुभवत्वं न स्वीकृतं किन्तु अनुभवत्वम् अन्यत्रैव चैतन्ये स्वीकृतं त्वया। तद्वत् द्वेषविरोधिवृत्तौ इच्छात्वं न स्यात्। इच्छात्वम् अन्यत्र कुत्रचित् भवतु इति आक्षेपः। अयं समीचीनः प्रश्नः न। यतोहि यत्किञ्चित् साम्यं स्वीकृते यत्किञ्चित् आपाद्यते। समाधानं किं वक्तव्यम् इत्युक्ते वृत्तौ अनुभवत्वस्वीकारे बाधकं वर्तते किन्तु द्वेषविरोधिनी या वृत्तिः तत्र इच्छात्वं स्वीक्रियते चेत् बाधकं किमपि नास्ति। बाधकं तत्र वृत्तेः अनुभवत्वे बाधकं वर्तते इति कृत्वा वृत्तौ अनुभवत्वं न स्वीकृतम्। अनुभवत्वं तु चैतन्ये वर्तते इति उक्तम्। किन्तु वृत्तौ इच्छात्वं स्वीक्रियते चेत् किं बाधकम्? इच्छात्वमपि अन्यत्र कुत्रचित् किमर्थं भवेत्? बाधकं वक्तव्यं। वृत्तेः अनुभवत्वं नास्ति इत्यत्र बाधकं वर्तते। श्रुत्या उक्तं ज्ञानरूपं चैतन्यमिति। सत्यं ज्ञानम् अनन्तं ब्रह्म विज्ञानम् आनन्दं ब्रह्म इति श्रुत्या उक्तम्। आनन्द किं ज्ञानरूपत्वं चैतन्यस्य वृत्तेः न। वृत्तेस्तु जडत्वम् अतोऽन्यदार्थं नेह नानास्ति किञ्चन इत्यादयः श्रुतयः सन्ति। अतः वृत्तेः अनुभवत्वं बाधितम् इति कृत्वा अनुभवत्वम् अन्यत्र वर्तते। किन्तु अन्तःकरणवृत्तौ इच्छात्वं मास्तु इत्यत्र किं बाधकम्? काचित् वृत्तिः इच्छारूपा इत्युक्ते कः क्लेशः? बाधकं किमपि नास्ति। पश्यन्तु तत्र घटं जानामि, घटः प्रकाशते,
इत्यत्र जानामि इत्यत्र धात्वर्थः वृत्तिरूपं ज्ञानं, प्रकाशते इति तु वृत्तिरूपज्ञानापेक्षया अन्यः प्रकाशः अनुभवसिद्धः। तद्वदत्र अस्ति वा इच्छास्थले? नास्ति। अतः वृत्तेः इच्छात्वं स्वीक्रियते चेत् बाधकं किमपि नास्ति। बाधकं स्यात् चेत् अस्तु, द्वेषविरोधिनी वृत्तिः वर्तते, तत्र इच्छात्वं मास्तु, इच्छात्वम् अन्यत्र कुत्रचिदस्तु इति प्रष्टुं शक्येतापि, किन्तु बाधकमेव नास्ति चेत् किमर्थं तथा स्वीकर्तव्यम् इति आशयेन अग्रिमः प्रश्नः वर्तते। ननु यथा अज्ञानविरोधिवृत्तौ अनुभवत्वं नास्ति, किन्तु अन्यत्र अज्ञानविरोधिवृत्तौ अनुभवत्वं नास्ति, अनुभवत्वम् अन्यत्र चैतन्ये वर्तते, तथा द्वेषविरोधिवृत्तेः अन्यत्र इच्छात्वम् इत्यपि स्यात् इति। कश्चित् प्रश्नः, साम्यं किम् इत्युक्ते अज्ञानविरोधित्वं वर्तते चेदपि ज्ञानत्वं यथा न स्वीकृतं, तद्वदेव द्वेषविरोधित्वं वर्तते चेदपि इच्छात्वम् अन्यत्रैव भवतु, वृत्तौ मास्तु इति चेत् न। बाधकसत्त्व असत्त्वाभ्यां विशेषात् वृत्तौ अनुभवत्वं न स्वीकृतं, बाधकं वर्तते इति कृत्वा, बाधकं वर्तते, बाधकस्य सत्त्वं वर्तते इति कृत्वा वृत्तौ इच्छात्वं स्वीक्रियते, कुतः बाधकं नास्ति इति कृत्वा, बाधक असत्त्वं वर्तते इति कृत्वा, बाधकसत्त्व असत्त्वाभ्यां विशेषात् वृत्तौ अनुभवत्वस्वीकारे बाधकम् अस्ति, वृत्तौ इच्छात्वस्वीकारे बाधकं नास्ति इति सरलया भाषया वक्तुं शक्यते। किञ्च द्वितीया युक्तिः, अत्र इव तत्र सकर्मक अकर्मक विलक्षण क्रिया अननुभवाच्च। अत्र इत्युक्ते ज्ञानस्थले, प्रकाशते इति अकर्मकतया अन्यत् किञ्चित् अनुभूयते, जानाति इत्यत्र सकर्मकतया वृत्तिरूपं ज्ञानम् अनुभूयते। अत्र इव ज्ञानस्थले यथा इत्युक्ते संविदनुभवोऽपि वर्तते, वृत्तिरूपज्ञानम् अपि अनुभूयते, तद्वत् तत्र किमस्ति, तत्र किमपि नास्ति। अत्र इव, अत्र इत्युक्ते ज्ञानस्थले इव, तत्र इच्छास्थले सकर्मक अकर्मक विलक्षण क्रिया अनुभूयते वा न अनुभूयते? सकर्मक अकर्मक विलक्षण क्रिया अननुभवाच्च इदं जातम्। इतः परं किं, यथा च वृत्त्यतिरिक्तभानसिद्धिः तथा स्वयं ज्योतिष्त्वप्रस्तावे विस्तरेण वक्ष्यामः। वृत्त्यतिरिक्तं संविद्रूपं ज्ञानं वर्तते इति विस्तरेण प्रतिपाद्यते। स्वप्रकाशत्वनिरूपणम् इति एकं प्रकरणमस्ति, आत्मनः स्वप्रकाशत्वनिरूपणम्, इदं द्वितीयपरिच्छेदे वर्तते। चित्सुख्याम् आदौ एव विचारः अस्ति खलु, तं विचारम् अधिकृत्य न्यायामृतकारैः यो यः आक्षेपः कृतः तत्समाधानार्थं द्वितीयपरिच्छेदे प्रकरणमस्ति, तत्र विस्तरेण इदम् उपपाद्यते। वृत्त्यपेक्षया अन्यत् संविद्रूपं ज्ञानं स्वीकर्तव्यं, तत्र किं कारणं किं प्रमाणम् इति सर्वं विस्तरेण तस्मिन् प्रकरणे निरूप्यते। यथा च वृत्त्यतिरिक्तभानसिद्धिः तथा स्वयं ज्योतिष्त्वप्रस्तावे विस्तरेण वक्ष्यामः इति जातम्। इतः परम् अन्यः प्रश्नः। कः प्रश्नः इत्युक्ते, अस्तु एतावत्पर्यन्तं तेन पूर्वपक्षिणा प्रयत्नः कः कृतः इत्युक्ते चैतन्यस्य प्रकाशकत्वं किमर्थं वृत्तेरेव प्रकाशकत्वं भवतु इति, तत्र सर्वस्यापि समाधानम् उक्तम्। इदानीं सः किं वदति, अस्तु नाम चैतन्यस्य विषयप्रकाशकत्वं स्वीक्रियते मया, किन्तु तथापि वृत्तेः निर्गमनं मास्तु इति। वृत्तेः विषयदेशपर्यन्तं गमनं किमर्थम् अपेक्षितं, तत्र आक्षेपः। एतावत्पर्यन्तं वृत्तेरेव प्रकाशकत्वं भवतु, चैतन्यं किमर्थम् अपेक्षितम् इत्यादि प्रश्नं कृतवान्। इतः परं किं वदति, अस्तु चैतन्यस्य विषयप्रकाशकत्वं, किन्तु वृत्तेः विषयदेशपर्यन्तं गमनं किमर्थम् अपेक्षितं? वृत्तिः अत्रैव तिष्ठतु, विषयदेशपर्यन्तं किमर्थं गच्छति इति प्रश्नः वर्तते। अस्माभिः प्रतिकर्मव्यवस्था निरूपणावसरे उक्तं किल, तैजसम् अंतःकरणं चक्षुरादिद्वारा निर्गत्य विषयदेशं गत्वा तदाकारेण परिणमते, स एव परिणामः वृत्तिरित्युच्यते। तर्हि वृत्तेर्निर्गमनम् अङ्गीकृतम् अस्माभिः, तत्र इदानीं प्रश्नं करोति, वृत्तेर्निर्गमनं कुतः अपेक्षितं वर्तते? पश्यन्तु, ननु अस्तु चैतन्यस्य विषयप्रकाशकत्वं, तथापि अंतःकरणस्य देहात् निर्गतिः न कल्प्या। पश्यन्तु, अंतःकरणं देहात् निर्गच्छति, विषयदेशपर्यन्तं गच्छति, इदं सर्वं किमर्थं कल्पनीयम्?
चैतन्यस्य विषयप्रकाशकत्वम् अस्तु नाम, किन्तु मनः तत्र गच्छति इति, मनः एतद्देहः तत्र गच्छति इति किमर्थं कल्पनीयम्? भोः, परोक्ष अपरोक्ष वैलक्षण्यं कथं स्यात् तर्हि? परोक्षस्थलेऽपि वृत्तिः अत्रैव वर्तते, अपरोक्षस्थलेऽपि वृत्तिः अत्रैव वर्तते चेत् वैलक्षण्यं कथम् उपपादयितुं शक्यते? अस्माभिः वैलक्षण्यम् इदमेव उक्तं, यत्र मनः विषयदेशपर्यन्तं गत्वा तदाकारेण परिणमते, तादृशस्थले एव विषयावच्छिन्नचैतन्याभिन्नत्वं प्रमाणचैतन्यस्य भवति, तत्र अपरोक्षज्ञानम् इति व्यवह्रियते। यत्र प्रमात्रभिन्नत्वं भवति तत्र विषयस्य अपरोक्षत्वं भवति। प्रमात्रभिन्नत्वम् अपेक्षितं चेत् त्रिविधानामपि चैतन्यानां तत्र अभेदः अपेक्षितः, तदर्थम् उपाधीनाम् एकदेशस्थत्वम् अपेक्षितम्, अतः वृत्तिस्तत्र गच्छति इति खलु अस्माभिरुक्तं। यदि पूर्वपक्षिणा उच्यते तत्र गमनं मास्तु, तर्हि परोक्षापरोक्षव्यवस्था कथम् उपपादनीया इति एकः प्रश्नः। सः तस्य समाधानं करोति। किं वदति पश्यन्तु, ननु अस्तु चैतन्यस्य विषयप्रकाशकत्वं, तथापि अंतःकरणस्य देहात् निर्गतिः न कल्पनीया। सम्यक्। इतः परं या पंक्तिर्वर्तते सा पंक्तिः कुतः इत्युक्ते परोक्षवैलक्षण्यं कथम् इति पूर्वपक्षिणापि उपपादनीयं खलु। परोक्षापेक्षया अपरोक्षस्थले किं वैलक्षण्यम्? अस्माभिस्तु इदमेव वैलक्षण्यम् उक्तम्। अपरोक्षस्थले वृत्तिः विषयपर्यन्तं गच्छति, परोक्षस्थले तु अत्रैव धीसमुल्लासो भवति इति वैलक्षण्यम् अस्माभिरुक्तं। किन्तु देहान् निर्गतिर्न कल्पनीया चेत् किं वैलक्षण्यम्? सः वैलक्षण्यं वदति, पश्यतु, परोक्षवैलक्षण्याय विषयस्य अभिव्यक्त अपरोक्षचिदुपराग एव वक्तव्यः। विषयस्य अभिव्यक्त अपरोक्षचिदुपरागः यदा वर्तते तदानीं विषयस्य अपरोक्षत्वं वर्तते इति स्वीक्रियताम्। विषयस्य यदा अभिव्यक्त अपरोक्षचिदुपरागो वर्तते तदानीं विषयः अपरोक्षः इति उच्यताम्। तदर्थं वृत्तेर्गमनं मास्तु इति। किन्तु कदा तर्हि तादृशः चिदुपरागो भवति? अपरोक्षचिदुपरागः, अभिव्यक्त अपरोक्षचिदुपरागः कदा भवति इत्युक्ते अपरोक्षवृत्तिः यदा भवति, अपरोक्षवृत्तिर्यदा भवति तदानीम् अपरोक्षचिदुपरागो भवति। अपरोक्षवृत्तिस्तत्र गच्छति इति न, अपरोक्षवृत्तिः अत्रैव कुत्रचित् भवति। वृत्तौ अपरोक्षत्वं नाम किञ्चित् कल्प्यतामिति पूर्वमपि अयं प्रश्नः कृतः। वृत्तौ एव अपरोक्षत्वं वा परोक्षत्वं वा भवतु इति विशेषः। तद्वदेव प्रश्नः। काचित् अपरोक्षवृत्तिः इत्युक्ते वृत्तौ कश्चित् विशेषो वर्तते। कः विशेषः इत्युक्ते कारणजन्यः विशेषो भवतु। इत्युक्ते इन्द्रियसन्निकर्षादिना या वृत्तिर्जायते सा अपरोक्षवृत्तिर्भवतु, अनुमानप्रमाणेन या वृत्तिर्जायते सा परोक्षवृत्तिर्भवतु, शब्दप्रमाणेन या वृत्तिर्जायते सा परोक्षवृत्तिर्भवतु। कारणाधीनं वृत्तेः परोक्षत्वं वा अपरोक्षत्वं वा, अपरोक्षवृत्तिरपि अत्रैव परोक्षवृत्तिरपि अत्रैव। कदा कस्याः वृत्तेः अपरोक्षत्वम्? अपरोक्षवृत्तिः का इत्युक्ते तदर्थं कारणं चिन्तनीयम्। इन्द्रियसन्निकर्षाधीना या वृत्तिः सा अपरोक्षवृत्तिरिति उच्यताम्। भिन्नप्रमाणजन्या या वृत्तिः सा परोक्षवृत्तिरिति उच्यताम्। यदाकारा अपरोक्षवृत्तिर्वर्तते, यदा अपरोक्षवृत्तिर्वर्तते तदानीम् अपरोक्षचैतन्योपरागो भवति, तदानीं विषयस्य अपरोक्षत्वम् इति वक्तुं शक्यते। वृत्तेर्निर्गमनं विनैव इति पूर्वपक्षी मन्यते। किञ्च वृत्तेः निर्गमनम् अस्ति चेत् एका अव्यवस्थापि तेन आपाद्यते। वृत्तेर्निर्गमनम् अस्ति चेत् का अव्यवस्था भवति इत्युक्ते अतिप्रसङ्गः। अव्यवस्था इत्युक्ते अतिप्रसङ्गः आपाद्यते। कः अतिप्रसङ्गः इत्युक्ते ध्रुवनक्षत्रं मया दृश्यते इति चिन्त्यताम्। ध्रुवनक्षत्रं मया दृश्यते इत्युक्ते मदीयम् अन्तःकरणं तावत्पर्यन्तं गच्छेत्। तर्हि मदीयम् अन्तःकरणं तावत्पर्यन्तं गच्छति इत्युक्ते प्रभावत् गच्छति। मया पूर्वमुक्तम्, इदं शरीरं परित्यज्य मनः गच्छति इति न वक्तव्यम्। यतोहि इदं शरीरं परित्यज्य मनः गच्छति चेत् अस्य मरणं भविष्यति इति आशयः। अतः इदं शरीरं परित्यज्य गच्छति इति नास्ति। किन्तु मनः इतः आरभ्य कियत्पर्यन्तं गच्छति? ध्रुवनक्षत्रपर्यन्तं गच्छति। तर्हि प्रभाकारेण गच्छति, दण्डायमानं वर्तते इति। तर्हि मध्ये मध्ये यदस्ति तत् सर्वं दृश्येत। इतः आरभ्य ध्रुवनक्षत्रपर्यन्तं मदीयं मनः प्रभाकारेण गतमस्ति चेत्, टार्च् लैट्
प्रभाकारेण गतम् अस्ति चेत् मध्ये मध्ये यद्यद् वर्तते तत्सर्वं दृश्येत इति अतिप्रसङ्गः। मध्ये किं वर्तते इत्युक्ते परमाणुवादयः वर्तन्ते। बहवः परमाणवः तत्र मध्ये मार्गे भवेयुः, तेषां दर्शनं कुतो नास्ति। किञ्च नेत्रे कज्जलम् अञ्जनं कज्जलं वर्तते, तदपि दृश्येत। एतावत् नाम इतः आरभ्य तावत्पर्यन्तं मनः गच्छति इत्युक्ते मध्ये यद्यदस्ति तदपि दृश्येत इति आपादनं करोति। किन्तु वस्तुतः इदम् आपादनं समीचीनं नास्ति, यतोहि नैयायिकानां मतं स्वीक्रियतां, तेषां मते मनः न गच्छति किन्तु चक्षुः गच्छति। तर्हि तत्रापि समानः प्रश्नः मया कर्तुं शक्यते, तर्हि तत्रापि मध्ये मध्ये परमाणवः भवेयुः, तर्हि ते कुतः न दृश्यन्ते इत्युक्ते तेन यत् कारणमुच्यते परमाणौ महत्त्वं किं महत्त्वं नास्ति इति कृत्वा न दृश्यन्ते इत्युक्ते मयापि तदेव वक्तुं शक्यते। अतः समीचीनः प्रश्नः इति अभिप्रायो नास्ति, किन्तु एतादृशः अतिप्रसङ्गोऽपि तेन उपपादितः अस्ति। किमस्ति, अस्माभिस्तु प्रभादृष्टान्तेन व्यवस्था कर्तव्या। इदानीम् अस्मिन् प्रकोष्ठे प्रभा वर्तते चेत्, तस्मिन् प्रकोष्ठे अन्धकारः वर्तते चेत्, तस्मिन् प्रकोष्ठे यः घटः सः कदा द्रष्टुं शक्यते, यदा प्रभा तत्र भवेत् तदानीमेव खलु। प्रभा अत्रैव चेत् सः घटः अपरोक्षो भवति वा न, प्रभायाः तेन घटेन सह सम्बन्धः अपेक्षितः, तदानीमेव घटस्य अपरोक्षत्वं तत्र भवति। तर्हि प्रभादृष्टान्तेन एव मया मनोवृत्तिः तत्र गच्छति इति स्वीकृतमस्ति। अत्र विद्यमाना प्रभा अन्यत्र विद्यमानस्य तमसः नाशं कर्तुं यथा न शक्नोति, तद्वत् अत्र विद्यमाना वृत्तिः तत्र घटावच्छिन्न चैतन्यावारकस्य अज्ञानस्य निवृत्तिं कर्तुं न शक्नोति, तत्रैव गत्वा कर्तव्या इति अभिप्रायेण मया प्रक्रिया कल्पिता अस्ति। किन्तु अयं किं वदति, प्रभादृष्टान्तः अत्र न चलति। प्रभास्थले तथा भवतु, प्रभास्थले तु विषय संश्लिष्टायाः एव प्रभायाः तमोनाशकत्वं, किन्तु वृत्तेस्तथा मास्तु। वृत्तौ एव अपरोक्षत्वम् इति कश्चित् धर्मो भवतु। या वृत्तिः इन्द्रियसन्निकर्षजन्या वर्तते सा वृत्तिः अपरोक्षा इति उच्यताम्। अपरोक्षवृत्तिर्वर्तते चेत् तत्र अपरोक्षचिदुपरागो भवति, अतः विषयस्य अपरोक्षत्वं भवति। अन्यथा अतिप्रसङ्गः ध्रुवपर्यन्तं यदि मनः गच्छति तर्हि मध्यमार्गे ये वर्तन्ते तेषां सर्वेषामपि अपरोक्षत्वं स्यादिति आपादनं। वस्तुतः आपादनं सम्यक् नास्ति, यतोहि नैयायिकानां मतेपि सः दोषः अस्माभिः आक्षेप्तुं शक्यते एव। पश्यन्तु किमस्ति, प्रश्नः दीर्घः अस्ति, बहूनि वाक्यानि सन्ति, परस्परं वाक्यानां तत्र सङ्गत्यादिकं सम्यक् ज्ञातव्यम्। ननु अस्तु चैतन्यस्य विषयप्रकाशकत्वं, तथापि अंतःकरणस्य देहात् निर्गतिः न कल्प्या। स्पष्टं? तर्हि एतदुपरि प्रश्नः, परोक्षापरोक्षवैलक्षण्यं कथम् इति प्रश्नः। तस्य समाधानार्थम् अग्रिमा पङ्क्तिः पूर्वपक्षिणा एव उच्यते समाधानं। परोक्षवैलक्षण्याय विषयस्य अभिव्यक्त अपरोक्षचिदुपरागः एव वक्तव्यः। यदा विषयस्य अभिव्यक्त अपरोक्षचिदुपरागो भवति तदानीं विषयस्य अपरोक्षत्वं भवति। एतदर्थं वेदान्तिना तु वृत्तेस्तत्र गमनम् अस्ति चेदेव अपरोक्षचिदुपरागः विषयेण सह भवति इत्यादिकं प्रतिपादितं। किन्तु अयं पूर्वपक्षी वदति इदानीं प्रश्नः कः, अग्रिमः प्रश्नः, अभिव्यक्त अपरोक्षचिदुपरागः कदा भवति इत्युक्ते तद्वदति चिदुपरागादौ च अपरोक्षवृत्तेः तदाकारत्वमेव तन्त्रं। घटेन सह चिदुपरागः, चिदुपरागः इत्युक्ते चित्सम्बन्धः, घटेन सह चिदुपरागो भवेत् चेत् अपरोक्षवृत्तेः घटाकारत्वम् अपेक्षितं। यदा घटाकार अपरोक्षवृत्तिर्जायते तदानीं घटेन सह अपरोक्षचिदुपरागो भवति इति स्वीक्रियताम्। तदानीं महोदय प्रश्नः, भोः श्रूयते वा? किं? श्रूयते वा? हा, श्रूयते। मम एकः प्रश्नः अस्ति। हम्म। तत्र परोक्षवैलक्षण्याय विषयस्य अभिव्यक्त अपरोक्षचिदुपरागः एव वक्तव्यः खलु। अयम् अंशः मया सम्यक्तया न अवगतः, एकवारं यदि एवम् प्रतिपाद। एवं पश्यन्तु, हा पुनः निरूप्यते मया। अंतःकरणस्य देहान् निर्गतिः न कल्प्या इति उक्तं। तदानीं वेदान्तिना सिद्धान्तिना प्रश्नः कर्तव्यः। कः प्रश्नः कर्तव्यः? तर्हि परोक्षापरोक्षयोः व्यवस्था कथं क्रियते? वेदान्तिना तु सम्यक् व्यवस्था कृता अस्ति। का व्यवस्था इत्युक्ते यदा अंतःकरणं विषयदेशं प्रति गच्छति तादृशस्थले अपरोक्षज्ञानं जायते, विषयस्य अपरोक्षत्वं भवति।
यदा तु अत्रैव धीसमुल्लासो भवति तदानीं विषयस्य अपरोक्षत्वं नास्ति इति अस्माभिः व्यवस्था कृता। भवान् अधुना वदति तत्र देहान् निर्गतिः नैव अपेक्षिता, अत्रैव धीसमुल्लासः पर्याप्तः, तर्हि मम अधिकारो वर्तते, अहं प्रश्नं करोमि, परोक्षापेक्षया अपरोक्षस्थले किं वैलक्षण्यं स्यात्? तदानीं सः उत्तरं वदति, यदा विषयस्य यदा विषयस्य अपरोक्षचैतन्येन सह सम्बन्धो भवति तदानीं विषयोऽपि अपरोक्षो भवति इति स्वीकर्तव्यम्। यदा विषयस्य सम्बन्धः कथं भवति महोदय? विषयेन साकं सम्बन्धः कथं भवति तेषां मध्ये? तदेव, तत् अग्रिमः प्रश्नः स एव। कदा भवति? तर्हि विषयस्य अपरोक्षचिदुपरागः कदा भवति इति अग्रिमः प्रश्नः। तदानीं सः उत्तरं वदति, यदा अपरोक्षवृत्तेः विषयाकारत्वं भवति। उदाहरणार्थम् इदानीं विषयपदं परित्यज्य अहं घटपदं स्वीकरोमि। घटः कदा अपरोक्षो भवति? यदा घटस्य अपरोक्षचिदुपरागो भवति तदानीं घटस्य अपरोक्षत्वं भवति। तदानीं प्रश्नः कः? घटस्य अपरोक्षचिदुपरागः कदा भवति? तस्य सः उत्तरं वदति, यदा अपरोक्षवृत्तेः घटविषयकत्वं भवति, घटाकारत्वं भवति। सरलया भाषया, यदा घटाकारा अपरोक्षवृत्तिर्जायते, यदा घटाकारा अपरोक्षवृत्तिर्जायते तदानीं घटस्य अपरोक्षचिदुपरागो भवति। यदा घटस्य अपरोक्षचिदुपरागो भवति तदा घटस्य अपरोक्षत्वं भवति। क्रमः अवगतो वा? यदा यदा घटाकारा अपरोक्षवृत्तिर्जायते तदा अत्रैव जायते, वृत्तिः अत्रैव जायते। सा नेक् अग्रिमः प्रश्नः कः? अत्रैव वृत्तिर्जायते चेत् इयम् अपरोक्षा वृत्तिः इति कथं वक्तुं शक्यते इति अग्रिमः प्रश्नः। अतः मया उक्तं क्रमेण ज्ञातव्यम्। परोक्षवैलक्षण्यं पूर्वपक्षिणा उपपादनीयमस्ति। सः किं वदति? विषयस्य अपरोक्षत्वं तदा यदा विषयस्य अपरोक्षचिदुपरागः। अग्रिमः प्रश्नः, कदा विषयस्य अपरोक्षचिदुपरागः? यदा अपरोक्षवृत्तेः विषयाकारत्वं तदा विषयस्य अपरोक्षचिदुपरागः। अग्रिमः प्रश्नः, वृत्तेः अपरोक्षत्वं कदा? यदि अस्माभिः तु वैलक्षण्यम् उक्तं, वृत्तिस्तत्र गच्छति चेत् अपरोक्षवृत्तिः, अत्रैव अस्ति चेत् परोक्षवृत्तिः इति उक्तम्। अत्रैव अस्ति इत्युक्ते सुखादिस्थलेन सुखम् अत्रैव अस्ति, वृत्तिरपि अत्रैव अस्ति चेत् क्लेशो नास्ति, तदन्यत्। वृत्तिः यदि विषयदेशे वर्तते तर्हि इति अस्माभिः, तत्र विषयः दूरे अस्ति चेत् दूरे गन्तव्यं, विषयः सुखादिकम् अत्रैव अस्ति चेत् अत्रैव पर्याप्तं, तदन्यत्। इदानीं किं? तेन तु वैलक्षण्यं वक्तव्यं खलु। वृत्तिः कदा अपरोक्षा भवति इत्युक्ते सः वदति, यदा वृत्तिः इन्द्रियसन्निकर्षजन्या तदानीं वृत्तिः अपरोक्षवृत्तिः इति उच्यते। यदा वृत्तिः अनुमानादिप्रमाणजन्या तदा वृत्तिः परोक्षा इति उच्यते। तर्हि नाम कारणाधीनं वृत्तेः परोक्षत्वं वा अपरोक्षत्वं वा, वृत्तेः कारणं यदि प्रत्यक्षप्रमाणं तर्हि अपरोक्षवृत्तिः इति व्यवह्रियताम्। वृत्तेः कारणं यदि अनुमानादिकं तर्हि परोक्षवृत्तिः। तर्हि इदानीं कः क्रमः? घटस्य अपरोक्षत्वं कदा? यदा घटस्य अपरोक्षचिदुपरागः। घटस्य अपरोक्षचिदुपरागः कदा? यदा अपरोक्षवृत्तेः घटाकारत्वं तदा। कदा घटाकारा अपरोक्षवृत्तिः? यदा इन्द्रियसन्निकर्षाधीना सा वृत्तिर्भवति तदानीं सा वृत्तिः घटाकारा च अपरोक्षा च भवति इति तेन उच्यते। सम्यक् एतत् सर्वमहं पङ्क्तितः कथं लभ्यते इति पश्यामि। परोक्षवैलक्षण्याय विषयस्य अभिव्यक्त अपरोक्षचिदुपरागः एव वक्तव्यः। अस्तु, चिदुपरागः कथं? चिदुपरागादौ च अपरोक्षवृत्तेः तदाकारत्वमेव तन्त्रम्, तस्य च तत्संश्लेषं विनापि, विषयसंश्लेषं विनापि परोक्षवृत्तेः इव तत्सन्निकृष्टकरणजन्यत्वेनैव उपपत्तिः। इत्युक्ते सन्निकृष्टकरणजन्या या अन्तःकरणवृत्तिः सा अपरोक्षा अन्तःकरणवृत्तिः। यत्र सन्निकृष्टकरणजन्यत्वं वृत्तौ नास्ति तत्र परोक्षत्वं भवतु इति। वस्तुतः तत्र समयः समाप्तः, किन्तु प्रश्नः एव सर्वांशेन न समाप्तः वर्तते। अतः श्वः कक्षायाम् अस्य प्रश्नस्य पुनरपि विस्तरेण अनुवादं कृत्वा उत्तरं पश्यामः।
अन्यः कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्यते, अन्यथा अत्र समापयामः। महोदय, चैतन्यम् अज्ञानस्य विरोधी नास्ति इति उक्तम्। हा, चैतन्यम् अज्ञानस्य विरोधी नास्ति इति उक्तं। चैतन्यं तु ब्रह्म एव, ब्रह्म तु ज्ञानस्य रूपं, तर्हि ज्ञानं कथम् अज्ञानस्य विरोधी नास्ति इति हा, मम संशयः। हा, समीचीनः प्रश्नः। किन्तु इदानीं ब्रह्म अस्ति न वा? अस्ति न वा? ब्रह्म अस्ति न वा? अस्ति। अज्ञानमपि अस्ति खलु? आमां, परन्तु अनुभवः तु नास्ति खलु, ब्रह्म अस्ति इति अनुभवः तु नास्ति। तन्मास्तु, अनुभवो मास्तु। तर्हि अनुभवः इत्युक्ते तद् वृत्तिरूपं ज्ञानमेव। अवगतं वा? ब्रह्मानुभवः, ब्रह्मसाक्षात्कारः इत्युक्ते अखण्डाकारा वृत्तिः। आम्। सत्यं खलु? तर्हि आमां। वृत्तिरस्ति चेत् अज्ञानं न भवति। तर्हि अज्ञानस्य विरोधी किं? ब्रह्म वा वृत्तिर्वा? वृत्तिः एव। वृत्तिरेव। पश्यन्तु, ब्रह्म अधुनापि वर्तते, आम्। किन्तु अज्ञानमपि वर्तते खलु? तेनैव आमां। अवगम्यते ब्रह्म अज्ञानस्य विरोधी न। किन्तु यदा तत्त्वमस्यादि महावाक्यजन्या अखण्डाकारान्तःकरणवृत्तिर्जायते, तस्याः वृत्तेरेव ब्रह्म साक्षात्कारः इति नाम। तदानीमेव खलु आम्। अज्ञानस्य निवृत्तिः। तर्हि अज्ञानस्य विरोधिनी वृत्तिरेव, वृत्तिरेव या कापि घटवृत्तिः इति न। आम्। घटवृत्तिरपि घटाज्ञानस्य विरोधी। आमां। पश्यन्तु, घटविषयकम् अज्ञानं घटज्ञानेन निवर्तते इत्युक्ते घटज्ञानं किं ब्रह्मरूपं ज्ञानं वा वृत्तिरूपं ज्ञानं खलु? आमां। तर्हि वृत्तिरेव अज्ञानस्य विरोधिनी। ब्रह्म तु अज्ञानस्य विरोधी न, ब्रह्म तु अज्ञानस्य भासकं, तस्य भासा इदं सर्वम्। आमां। भवता ध्वनिः आत्मचैतन्यमेव न तत्। न श्रुतम्? मध्ये भवता ध्वनिः न आगतः। तदेव, तस्य भासा सर्वमिदं विभाति। इदं घटपटादिकं सर्वम् अज्ञानञ्च आमां। तस्य भासा भाति। आमां। तद्भानाभिन्नभानम् एतेषां वर्तते। आम्। तद्यदि अज्ञानस्य विरोधी स्यात् तर्हि अधुना अज्ञानं न भवेत्, यतोहि ब्रह्म सर्वदा वर्तते। आमां। किन्तु ब्रह्म वर्तते चेदपि अज्ञानं यदि अनुवर्तते तर्हि किं स्वीकर्तव्यं? ब्रह्म अज्ञानस्य विरोधी न। तर्हि किम् अज्ञानस्य विरोधी? तत्त्वमस्यादि महावाक्यजन्या या अखण्डाकारादिः। अखण्डाकारान्तःकरणवृत्तिः, तादृशवृत्तिप्रतिफलितचैतन्यम् अज्ञानस्य विरोधी। आमाम्। अयमेव आशयः। अस्तु, अस्तु, धन्यवादः। समापयामः। आमाम्। मायाकल्पितमातृकामुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। श्वः मिलामः। आमां, नमो नमः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।